अस्य श्रीघ्रातवाराही स्तोत्रमहामन्त्रस्य दूर्वासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीघ्रातवाराही मुद्रारूपिणी देवता हूं बीजं रं शक्तिः क्लीं कीलकं मम सर्वशत्रुक्षयार्थं श्रीघ्रातवाराही स्तोत्रजपे विनियोगः। उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां क्रातवाराहीं वन्देऽहं कार्यसिद्धये। स्वापहीनां मदालस्यामप्रमत्तामतामसीं दंष्ट्राकराळवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशीमुग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्यैः भस्मीकृत्वा जगत्त्रयं मोदयन्तीम् अट्टहासैर्मुहुर्मुहुः खड्गं च मुसलं चैव पाशं चोणितपात्रकं दधतीं पञ्चशाकैः स्वैः स्वर्णाभरणभूषितां कुञ्जामालां शङ्खमालां नानारत्नविभूषिता वैरिपत्नी कण्ठसूत्रच्छेदनक्षूररूपिणीं क्रोधाद्धतां प्रजाहन्तृ क्षूरिकेव स्थितां सदा जितरम्भोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्ताम् ईश्वरीं परदेवता विभज्य कण्ठदंष्ट्राभ्यां बिबन्दीमस्मृजं रिभोः कोगण्डमिव शार्दूलो गजकण्ठं यथा हरिः कपोदयाश्च वाराही पदत्यशनया रिभौ सर्वशत्रूं च शोष्यन्ति कबन्ति सर्वव्याधयः विधिविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभ कारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्तीं भक्षयामि तपःसाधकते रिपून् एभियानो ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगसृङ्मां समेदास्ति मज्जा शुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो अचिरात् प्राणहारिणीम् एवं विदां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराही कुरु नाशनं पातुमिच्छामि वाराही देवि त्वं रिपुकर्मदः मारयाशु महादेवी तद्गतां तेन कर्मणा आपदः शत्रुभूताय ग्रहोत्ताराजकाश्च याः नानाविधाश्च वाराही स्तम्भयाशु निरन्तरं शत्रुग्रामगृहां तेषान् राष्ट्राण्यपि च सर्वदा उच्चाडयाशु वाराही मृगवद्भ्रमदाशु तान् अमुकामुकसंज्ञांश्च शत्रूणांश्च परस्परं विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपवः तथा विद्वेषणं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराही भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसलः शत्रून् अशनेः पदनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु शकलीकृतान् हन्तु कात्राणि शत्रूणां दंष्ट्रा वाराहिते शुभे सिंहदंष्ट्रैः पादनकैः हत्वा शत्रून् सुदस्सहान् पादैर्निपीड्य शत्रूणां गात्राणि महिषो यथा दांस्ताटयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना किमुक्तैर्बहुभिर्वाक्यैः अचिरात् शत्रुनाशनं कुरु वश्यं कुरु वाराही भक्तवत्सले एतद्घ्रातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये दार्क्ष्यारूढां सुवर्णाभां
जपेत्तेषां न संशयः अचिराब्दुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्यायेज्जपेद्देवीम् आकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्रात्यलङ्कृताम् एवं ध्यायेज्जपेद्देवीं जनवश्यमाप्नुयात् दंष्ट्राद्भुतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेद्देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थता देवी साधकस्तत्र दुर्लभः इति श्रीघ्रातवाराही स्तोत्रं सम्पूर्णम्।